श्रीगुरुभ्यो नमः। हरिः ॐ। गणानां त्वा गणपतिगं हवाहवे कविं कवीनामुखमस्त्रवस्त्रमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनश्शन्नो विदिस्सीदसादनम्। महागणपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवत्रियवतो आनो दिवो बृहतस्पर्वताता सरस्वती जजता तन्तु यज्ञम्। हवं देवी जुजुषाणा घृताची शक्मान् गोमाजबुधिकृणोतु। वाग्देव्यै नमः। ॐ अस्य श्रीललितासहस्रनामस्तोत्रमालामन्त्रस्य वशिन्यादिवाग्देवता ऋषयः अनुष्टुप् छन्दः श्रीललिता परमेश्वरी देवता श्रीमद्भावभवकूटेति बीजं मध्यकूटेति शक्तिः शक्तिकूटेति कीलकं श्रीललिता महात्रिपुरसुन्दरी प्रसादसिद्धिद्वारा चिन्तितफलावात्यर्थे पारायणे विनियोगः। ध्यानं सिन्दूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत् तारानायकशेखरां स्मितमुखीमापीनवक्षोरुहां पाणिभ्यामलिपूर्णरक्तचषकं रक्तोत्फलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिकाम्। ॐ श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरे चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकलकत्कचा कुरविन्दमणिश्रेणीकनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजदलितस्थलशोभिता मुखचन्द्रकलङ्काव्रमृगनाभविशेषका वदनस्मरमाङ्गल्यगृहतोरणचल्लिका वक्त्रलक्ष्मीपरिवाहचलन्मीनाभलोचना नवचम्पकपुष्पाभनासादण्डविराजिता ताराकान्तितिरस्कारिणासाभरणभासुरा कदम्बमञ्जरीक्लृप्तकर्णपूरमनोहरा ताडङ्गयुललीभूततपनोटुडमण्डला पद्मरागशिलादर्शपरिभाविकलोलभू नवविद्रुमबिम्बश्रीण्यक्कारिणदगच्छदा शुद्धविद्याङ्कुराकारद्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोदसमाकर्षद्दिगन्तरा निजसल्लामपाधुर्यविनित्थस्थतिकच्छपे मन्दस्मितप्रभापूरमज्जत्कामेशमानसा अनाकसिलसादृश्यचुबुकश्रीविराजिता कामेशबद्धमाङ्गल्यसूत्रशोभितकन्धरा कनकाङ्गककेयूरकमनीयभुजान्विता रत्नग्रेवेरचिन्ताकलोलमुक्ताफलान्विता कामेश्वरप्रेमरत्नमणिप्रणितनस्तने नाभ्यालवालरोमालिलताफलकुचद्वये लक्षरोमलताधारतासमुन्नेयमध्यमा स्तनभारलनन्मध्यपट्टबन्धवलित्रया अरुणारुणकौसुम्भवस्त्रभास्वत्कटीतटी रत्नकिङ्किणिकारम्यरशनादामभूषिता कामेशज्ञातसौभाग्यमार्दवोरुद्ययान्विता। माणिक्यमकुटाकार जानत्वरविराजिता इन्द्रगोपपरिक्षिप्तस्मरतूणाभजङ्गिका गूढगोल्फाकूर्मपृष्ठजजत्तट्टददान्विता नखदीदिसञ्चन्न नमच्चत नमो गुणा पदद्वयप्रभाजालपराकृतसरोरुहा शिञ्जानमणिमञ्जीरमञ्जितश्रीपदाम्बुजा वरालीमन्दगमना महालावण्यशेवधिः सर्वारुणानवद्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्गस्था शिवा स्वाधीनवल्लभा सुमेरुमध्यशृङ्गस्था श्रीमन्नगरनायिका चिन्तामणिग्रहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवी संस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिगणसङ्घासक्तूयमानात्मवैभवा भण्डासुरवध्योद्युक्तशक्तिसेना समन्विता सम्पत्करी समारूढसिन्धुरव्रजसेविता अश्वारूढाधिष्ठिताश्वकोटिकोटिभिरावृता चक्रराजरथारूढसर्वायुधपरिष्कृता गेयचक्ररथारूढमन्त्रिणी परिसेविता गिरिचक्ररथारूढदण्डनाथा पुरस्कृता ज्वालामालिनिकाक्षिप्तवह्निप्राकारमध्यगा भण्डसैन्यवध्योद्युक्तशक्तिविक्रमहर्षिता नित्या पराक्रमाटोपनिरीक्षणसमुत्सुका भण्डपुत्रवध्योद्युक्तबाला विक्रमनन्दिता मन्त्रिण्यम्बा विरचितविशङ्क्रवदधूषिता विशुक्रप्राणहरणवाराही वीर्यनन्दिता कामेश्वरमुखालोककल्पितश्रीगणेश्वरा महागणेशनिर्भिन्नविघ्नयन्त्रप्रहर्षिता भण्डासुरेन्द्रनिर्मुक्तशस्त्रप्रत्यस्परर्षिणी कराङ्गुलिनखोत्पन्ननारायणदशाकृतिः महापाशुरतास्त्राग्निर्दग्धासुरसैनिका कामेश्वरास्त्रनिर्दग्धसबण्डासुरशून्यका ब्रह्मोपेन्द्रमहेन्द्रादिदेवसंस्तुतवैभवा हरनेत्राग्निसन्दग्धकामसञ्जीवनौषधे श्रीमद्भावभवकूटैकस्वरूपमुखपङ्कजा कण्ठाधःकडिपर्यन्तमध्यकूटस्वरूपिणी शक्तिकूटैकतापन्नकट्यधोभागधारिणी मूलमन्त्रात्मिका मूलकूटत्रलकलेवरा कुलामृतैकरसिका कुलसङ्केतपालिनी कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी अकुला समयान्तस्था समयाचारतः परा मूलाधारैकनिलया ब्रह्मग्रन्थिविभेदिनी मणिपूरान्तरुदिता विष्णुग्रन्थिविभेदिनी आज्ञाचक्रान्तरालस्था रुद्रग्रन्थिविभेदिनी सहस्राराम्भुजारूढा सुधासारा विभर्षिणी तडिल्लता समरुचिश्चक्रोपरिसंस्थिता महाशक्तिः कुण्डलिनी विसतन्तुतनीयसे भवानी भावनागम्या भवारण्यकुठारिका भद्रप्रिया भद्रमूर्तिर्भक्तसौभाग्यदायिनी भक्तिप्रिया भक्तिगम्या भक्तिवश्या भयापहा शाम्भवी शारराराध्या शर्वाणी शर्मदायिनी शाङ्करी श्रीकरी साध्वी शरच्चन्द्रनिभानना शातोदरी शान्तिमती निराधारा निरञ्जना निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया नित्यशुद्धा नित्यबुद्धा निरवद्या निरन्तरा निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वरा नीरागारागमथनी निर्मदा मदनाशिनी। निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी। निर्ममा ममताहन्त्री निष्पापा पापनाशिनी। निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी। निस्संशया संशयघ्नी निर्भवा भवनाशिनी। निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी। निर्नाशा मृत्युमथनी निष्क्रिया निष्परिग्रहा। निस्तुला नीलचकुरा निरपाया निरत्यया। दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा। दुष्टदूरा दुराचारशमनी दोषवर्जिता। सर्वज्ञा सान्द्रकरुणा समानाधिकवर्जिता। सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा। सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी। सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मनी। माहेश्वरी महादेवी महालक्ष्मी मृडप्रिया। महारूपा महापूज्या महापातकनाशिनी। महामाया महासत्त्वा महाशक्तिर्महारतिः। महाभोगा महेश्वर्या महावीर्या महाबला। महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी। महातन्त्रा महामन्त्रा महायन्त्रा महासना। महायागक्रमाराध्या महाभैरवपूजिता। महेश्वर महाकल्प महाताण्डव साक्षिणी। महाकामेश महिषी महात्रिपुरसुन्दरी। चतुष्षष्ट्युपचाराढ्या चतुष्षष्टिकलामयी। महाचतुष्षष्टिकोटियोगिनी गणसेविता। मनुविद्या चन्द्रविद्या चन्द्रमण्डलमध्यगा। चारुरूपा चारुहासा चारुचन्द्रकलाधरा। चराचर जगन्नाथा चक्रराजनिकेतना। पार्वती पद्मनयना पद्मरागसमप्रभा। पञ्चप्रेतासनासीना पञ्चब्रह्मस्वरूपिणी। चिन्मयी परमानन्दा विज्ञानघनरूपिणी। ध्यानध्यातध्येयरूपा धर्मा धर्मविवर्जिता। विश्वरूपा जागरिणी स्वपन्ती तेजसात्मिका। सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता। सृष्टिकर्त्रीं ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी। संहारिणी रुद्ररूपा तिरोधानकरीश्वरी। सदाशिवानुग्रहदा पञ्चकृत्यपरायणा। भानुमण्डलमध्यस्था भैरवी भगमालिनी। पद्मासना भगवती पद्मनाभसहोदरे। उन्मेषमिशोत्पन्नविपन्नभुवनावलिः। सहस्रशीर्षवदना सहस्राक्षी सहस्रपात्। आब्रह्मकीटजननी वर्णाश्रमविधायिनी। निजाज्ञारूपनिगमा पुण्या पुण्यफलप्रदा। श्रुतिसीमन्तसिन्दूरी कृतपादाब्जधूलिका। सकलागमसन्दोहशक्तिसम्पुटमौक्तिका। पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी। अम्बिकानादिनिधना हरिब्रह्मेन्द्रसेविता। नारायणी नादरूपा नामरूपविवर्जिता। ह्रीङ्कारी ह्रीमती हृद्या हेयोपादेयवर्जिता। राजराजार्चिता राज्ञी रम्या राजीवलोचना। रञ्जनी रमणी रस्या रणत्किङ्किणिमेखला। रमा राकेन्दुवदना रतिरूपा रतिप्रिया। रक्षाकरी राक्षसघ्नी रामा रमणलम्पटा। काम्या कामकलारूपा कदम्बकुसुमप्रिया। कल्याणी जगती कन्दा करुणारससागरा। कलावती कलालापा कान्ता कादम्बरी प्रिया। वरदा वामनयना वारुणी मदविह्वला। विश्वाधिका वेदवेद्या विन्ध्याचलनिवासिनी। विधात्री वेदजननी विष्णुमाया विलासिनी। क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी क्षयवृद्धिविनिर्मुक्ता क्षेत्रपालसमर्चिता विजया विमला वन्द्या वन्दारुजनवत्सला वाग्वादिनी वामकेशी वह्निमण्डलवासिनी भक्तिमत्कल्पलतिका पशुपाशविमोचिनी संहृता शेषपाषण्डा सदाचारप्रवर्तिका तापत्रयाग्निसन्तप्तसमाह्रादनचन्द्रिका तरुणी तापसाराध्या तनुमध्यातमोपहा चितिस्तत्पदलक्ष्यार्था चिदेकरसरूपिणी स्वात्मानन्दलवीभूतब्रह्माद्यानन्दसन्ततिः पराप्रत्यक्तिरूपा पश्यन्ती परदेवता मध्यमा वैखरीरूपा भक्तमानसहंसिका कामेश्वरप्राणनाडी कृतज्ञा कामपूजिता शृङ्गारससम्पूर्णा जया जालन्धरस्थिता ओड्याणपीठनिलया बिन्दुमण्डलवासिनी रहोयागक्रमाराध्या रहस्तर्पणतर्पिता सद्यप्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता षडङ्गदेवतायुक्ता षाड्गुण्यपरिपूरिता नित्यक्लिन्ना निरुपमा निर्वाणसुखदायिनी नित्या षोडशकारूपा श्रीकण्ठार्थशरीरिणी प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरे मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी महाकामेशनयनकुमुदाह्रादकौमुदे भक्तहार्दतमोभेदभानुमद्भानुसन्ततिः शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करे शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता अप्रमेया स्वप्रकाशा मनोवाचामगोचरा चिच्छक्तिश्चेतनारूपा जडशक्तिर्जडात्मिका गायत्री व्याहृतिः सन्ध्या द्विजवन्दनसेविता तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निस्सीममहिमा नित्ययौवनामदशालिनी मदघूर्णितरक्ताक्षी मदपाटलगण्डभूः चन्द्रनद्वदविद्याङ्गी चाम्ये कुसुमप्रिया कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी कुलकुण्डालया कौलमार्गतत्परसेविता कुमारगणनाथाम्बा तुष्टिपृष्टिमृतिः शान्तिस्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयाचलवासिनी सुमुखी नलिनी शुभ्रूशोभनासुरनायिका कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धचक्रनिलया रक्तवर्णा त्रिलोचना खट्वाङ्गादिप्रहरणा वरदैकसमन्विता पायसान्नप्रिया त्वक्स्था पशुलोकभयङ्करे अमृतादिमहाशक्तिसंवृता डाकिनीश्वरी अनाहताब्जनिलया श्यामा भावदनद्वया दंष्ट्रोज्ज्वलाक्षमालाधिधरा रुधिरसंस्थिता कालरात्र्यादिशक्त्योद्वृता स्निग्धोदनप्रिया महावीरेन्द्रवरदा राकिन्निम्बास्वरूपिणी मणिपूराब्जनिलया वदनत्रयसंयुता वज्राधिकायुधोपेता डामर्याधिविरावृता रक्तवर्णा मांसनिष्ठा गुणान्नप्रीतमानसा समस्तभक्तसुखदा लाकिन्निम्बास्वरूपिणी स्वाधिष्ठानाम्बुजगता चतुर्वक्त्रमनोहरा। शूलाध्यायसम्पन्ना पीतवर्णातिगर्विता मेदोनिष्ठा मधुप्रीता बन्धिन्यादिसमन्विता दध्यन्नासक्तहृदया काकिनीरूपधारिणी मूलाधाराम्भुजारूढा पञ्चवक्त्रास्थिसंस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता मुद्गौदना सत्यचित्ता साकिन्निम्बास्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना मज्जासंस्था हंसवती मुख्यशक्तिसमन्विता हरिद्रान्नैकरसिका हाकिनीरूपधारिणी सहस्रदलपद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी सर्वोदनप्रीतचित्ता याकिन्निम्बास्वरूपिणी स्वाहा स्वधामतिर्मेधा श्रुतिस्मृतिर्नुत्तमा पुण्यकीर्तिपुण्यलभ्या पुण्यश्रवणकीर्तना पुलोमजार्चिता बन्धमोचनी बन्धुरालका विमर्शरूपिणी विद्या व्यदादिजदत्प्रसूः सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी अग्रगण्या चिन्त्यरूपा कलिकल्पशनाशिनी कात्यायनी कालहन्त्री कमलाक्षनिषेविता ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी नित्यतृप्ता भक्तिनिधिर्नियन्त्री निखिलेश्वरी मैत्र्यादिवासनालभ्या महाप्रलयसाक्षिणी पराशक्तिपरानिष्ठा प्रज्ञानघनरूपिणी माध्वीपानालसामत्ता मातृकावर्णरूपिणी महाकैलासनिलया मृणानुदुदुर्लता महनीया दयामूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका कटाक्षकिङ्करीभूतकमलाकोटिसेविता शिरस्थिता चन्द्रनिभा भालस्थेन्द्रननुप्रभा हृदयस्थारविप्रख्या त्रिकोणान्तरदीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी दरान्दोलदीर्घाक्षी दरहासोज्ज्वलन्मुखे गुरुमूर्तिर्गुणनिधिर्गोमाता गुहजन्मभूः देवेशी दण्डनीतस्था दहराकाशरूपिणी प्रतिपन्मुख्यराकान्ततिथिमण्डलपूजिता कलात्मिका कलानाथा काव्यालापविनोदिनी सचामररमावाणी सव्यदक्षिणसेविता आदिशक्तिरमेयात्मा परमा पावनाकृतिः अनेककोटिब्रह्माण्डजननी दिव्यविग्रहा क्लीङ्कारी केवला गुह्या कैवल्यपददायिनी त्रिपुरा त्रिजदद्वन्द्वा त्रिमूर्तिस्थितिशेश्वरे त्र्यक्षरी दिव्यगन्धाढ्या सिन्दूरलितकाञ्चिता उमाशैलेन्द्रतनया गौरी गन्धर्वसेविता विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रहा सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी लोपामुद्रार्चिता लीला क्लुप्तब्रह्माण्डमण्डला अदृश्यादृश्यरहिता विज्ञात्रिवेद्यवर्जिता योगिनी योगदा योग्या योगानन्दा युगन्धरा इच्छाशक्तिज्ञानशक्तिक्रियाशक्तिस्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदसत्रूपधारिणी अष्टमूर्तिरजा जयत्री लोकयात्रा विधायिनी एकाकिनी भूमरूपा निर्द्वैताद्वैतवर्जिता अन्नदा वसुदा वृद्धा ब्रह्मात्मैक्यस्वरूपिणी बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दा बलिप्रिया। भाषारूपा बृहत्सेना भावाभावविवर्जिता। सुखाराध्या शुभकरी शोभना सुलभा गतिः। राजेश्वरी राज्यदायिनी राज्यवल्लभा। राजकृपा राजपीठनिवेशजजाश्रिता। राज्यलक्ष्मीष्कोशनाथा चतुरङ्गबलेश्वरी। साम्राज्यदायिनी सत्यसन्धा सागरमेखला। दीक्षिता दैत्यशमनी सर्वलोकवशङ्करे। सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी। देशकालापरिच्छिन्ना सर्वगा सर्वमोहिनी। सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी। सर्वोपाधिविनिर्मुक्ता सदाशिवपतिव्रता। सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी। कुलोत्तीर्णा भगाराध्या माया मधुमती मही। गणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया। स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी। सनकादिसमाराध्या शिवज्ञानप्रदायिनी। चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करे। नामपारायणप्रीता नन्दविद्यानटेश्वरी। मिथ्याजगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी। लास्यप्रियालयकरी लज्जारम्भादिवन्दिता। भवदावदधावृष्टिपापारण्यदवानला। दौर्भाग्यतूलवातूला जरात्वान्तरविप्रभा। भाग्याब्धिचन्द्रिका भक्तचित्तकेकिघनाघना। रोगपर्वतदम्भोलिर्मृत्युदारुकुठारिका। महेश्वरी महाकाली महाग्रासा महाशना। अपर्णा चण्डिका चण्डमुण्डा सुरनिषोदिनी। क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी। त्रिवर्गदात्री सुभगा त्र्यम्बका त्रिगुणात्मिका। स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः। ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता। दुराराध्या दुराधर्षा पाटली कुसुमप्रिया। महती मेरुनिलया मन्दारकुसुमप्रिया। वीराराध्या विराड्रूपा विरजा विश्वतोमुखे। प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी। मार्ताण्डभैवराराध्या मन्त्रिणीन्त्रस्तराज्यधूः। त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापरा। सत्यज्ञानानन्दरूपा सामरस्य परायणा। कपर्दिनी कलामाला कामधुक्कामरूपिणी। कलानिधिः काव्यकला रसज्ञा रसशेवधिः। पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा। परं ज्योतिः परं धाम परमाणुपरात्परा। पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी। मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका। सत्यव्रता सत्यरूपा सर्वान्तर्यामिणी सती। ब्रह्माणी ब्रह्मजननी बहुरूपा बुधार्चिता। प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः। प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी। विशृङ्खला विविक्तस्था वीरमाता व्यप्रसूः। मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी। भावज्ञा भवरोगग्नि भवचक्रप्रवर्तिनी। छन्दस्सारा शास्त्रसारा मन्त्रसारा तलोदरे। उदारकीर्तिरुद्भाव वैभवा वर्णरूपिणी। जन्ममृत्युजरा तप्तजनविश्रान्तिदायिनी। सर्वोपनिदुद्भुष्टा शान्ततीतकलात्मिका। गम्भीरा गगनान्तस्था गर्विता गानलोलुपा। कल्पनारहिता काष्ठा कान्ता कान्तार्थविग्रहा। कार्यकारणनिर्मुक्ता कामकेलितरङ्गिता। कनत्कनतुताटङ्का लीलाविग्रहधारिणी अजाक्षयविनिर्मुक्ता मुग्धा क्षिप्रप्रसादिनी अन्तर्मुखसमाराध्या बहिर्मुखसुदुर्लभा त्रयीत्रिवर्गनिलया त्रिस्था त्रिपुरमालिनी निरामया निरालम्बा स्वात्मा रामा सुधासुतिः संसारपङ्गनिर्मग्नसमुद्रणनपण्डिता यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी धर्माधाराधनाध्यक्षा धनधान्यविवर्धिनी विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी अयोनिर्योनिनिलया कूटस्था कुलरूपिणी वीरगोष्ठीप्रिया वीरा नैष्कर्म्यानादरूपिणी विज्ञानकलना कल्या विदग्धा वैन्दवासना तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी सामगानप्रिया सौम्या सदाशिवकुटुम्बिनी सव्यापसव्यमार्गस्था सर्वा पद्मिनिवारिणी स्वस्था स्वभावमधुरा धीरा धीरसमर्चिता चैतन्यार्घसमाराध्या चैतन्यकुसुमप्रिया सदोदिता सदा तुष्टा तरुणादित्यपाटला दक्षिणा दक्षिणाराध्या दरस्मेरुमुखाम्बुजा कौलिनी केवलानर्ध्य कैवल्यपददायिनी स्तोत्रप्रिया स्तुतिमती श्रुतिसंस्तुतवैभवा मनस्विनी मानवती महेशी मङ्गलाकृतिः विश्वमाता जगद्धात्री विशालाक्षी विरागिणी प्रगल्भा परमोदारा परामोदा मनोमये व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी पञ्चयज्ञप्रिया पञ्चप्रेतपञ्चादिशायिनी पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्योपचारिणी शाश्वती शाश्वतैश्वर्या शर्मदा शम्भुमोहिनी धराधरसुता धन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता शर्मातीता शमात्मिका बन्धूककुसुमप्रख्या बाला लीला विनोदिनी सुमङ्गली सुखकरी सुवेशाढ्या सुवासिनी सुवासिन्यच्चनप्रीता शोभना शुद्धमानसा विन्दुतर्पणसन्तुष्टा पूर्वजा त्रिपुराम्बिका दशमुद्रा समाराध्या त्रिपुरा शिवशङ्करे ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी योनिमुद्रा त्रिखण्डेशी त्रिगुणाम्बा त्रिकोणगा अनघातुरचारित्रा वाञ्छितार्थप्रदायिनी अभ्यासाचरज्ञाता षडत्वातीतरूपिणी अव्याजकरुणामूर्तिरज्ञातत्वान्तदीपिका आबालगोपविदिता सर्वानुल्लङ्घ्यशासना श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवशक्त्यैक्यरूपिणी ललिताम्बिका श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवशक्त्यैक्यरूपिणी ललिताम्बिका श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवशक्त्यैक्यरूपिणी ललिताम्बिका। एवं श्रीललितादेव्या नाम्नां साहस्रकञ्जवुः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तुते। सृष्टिस्थितिविनाशानां शक्तिभूते सनातने गुणाश्रये गुणमये नारायणि नमोऽस्तुते। शरणागतदीनार्थपरित्राणपरायणे सर्वस्यार्थिहरे देवि नारायणि नमोऽस्तुते। ॐ शान्ति शान्ति शान्तिः। श्रीमात्रे नमः। हरि ओम्।